ॐ श्रीमात्रे नमः श्रीसरस्वतीस्तोत्रं या कुन्देन्दुतुषारहारधवला शुभवस्त्रा या शुभवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्दे वै सदा पूजिता सा मां पातु सरस्वती भगवती निश्चेषजाड्यापहा దౌర్భిక్తర్భ స్ఫటికమనినీనీభైరక్షమా దానాకేన పద్మం సమకం పుస్తకం చాపరేణ భాసాండేందూశంక స్ఫటికమని భా భాసమానా సమానా సాయం నివసతు వదనే సర్వ్రసన్నా सुरा सुरैः सेवितपादपङ्कजाकरे विराजकमनीयपुस्तका विरिञ्चि पत्नी कमलासनस्थिता सरस्वती नृत्यतु वाचि मे सदा सरस्वती सरसिजकेसरप्रभा तपस्विनी सितकमलासनप्रिया गणस्तनी कमलविलोलोचना मनस्विनी भवतु वरप्रसादिनी सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सरस्वती नमस्तुभ्यं सर्वदेवि नमो नमः शान्तरूपे शशिधरे सर्वयोगे नमो नमः नित्यानन्दे निराधारे निष्कलायै नमो नमः विद्याधरे विशालाक्षि शुद्धज्ञाने नमो नमः शुद्धस्फटिकरूपायै सूक्ष्मरूपे नमो नमः शब्दब्रह्मिचतुर्हस्ते सर्वसिद्ध्यै नमो नमः मुक्तालङ्कृतसर्वङ्ग्यै मूलाधारे नमो नमः मूलमन्त्रस्वरूपायै मूलशक्यै नमो नमः मनोन्मनि महाभोगे वागीश्वरी नमो नमः वाङ्मयै वरदहस्ताय वरदायै नमो नमः वेदायै वेदरूपायै वेदान्तायै नमो नमः गुणदोषविवर्जिन्यै गुणदीप्यै नमो नमः सर्वज्ञाने सदानन्दे सर्वरूपे नमो नमः सम्पन्नायै कुमार्यै च सर्वज्ञेते नमो नमः योगानार्य उमादिव्यै योगानन्दे नमो नमः दिव्यज्ञानत्रिनेत्रायै दिव्यमूर्त्यै नमो नमः अर्धचन्द्रजटाधारी चन्द्रबिम्बे नमो नमः चन्द्रादित्यजटाधारी चन्द्रबिम्बे नमो नमः अनुरूपे महारूपे विश्वरूपे नमो नमः अणिमादृष्टसिद्धाय आनन्दायै नमो नमः ज्ञानविज्ञानरूपायै ज्ञानमूर्ते नमो नमः नानाशस्त्रस्वरूपाय नानारूपे नमो नमः पद्मजा च च पद्मरूपे नमो नमः परमेष्टै परामूर्तै नमस्ते पापनाशिनी महादेव्यै महाकाल्यै महालक्ष्म्यै नमो नमः महा, ब्रह्मविष्णुशिवायै च ब्रह्मनाद्यै नमो नमः कमलाकरपुष्पा च कामरूपे नमो नमः कपालिकर्मदीप्तायै कर्मधायै नमो नमः सायं प्रातः पटे नित्यं शूरव्याघ्रभयं नास्ति पठतां शृण्वतामपि इत्थं सरस्वतीस्तोत्रमगस्त्यमुनिवाचकं सर्वसिद्धिकरं नृणं सर्वपापप्रणाशनम् इति अगस्त्यमुनिप्रोक्त श्रीसरस्वतीस्तोत्रम् hmm.